चाञ्चल्यारुणलोचनाचितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदां चञ्चच्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जिता श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। कस्तूरी तिलकाञ्चितेन्दु विलसत् प्रोद्भासी फालस्थली कर्पूरद्रवमिश्रचूर्णखदिरा आमोदोलसद्वीटिका लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। राजन्मत्तमराणमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पदाम्भोरुहां राजीवायत मन्दमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसती षड्वैरिवर्गापहां षड्चक्रान्तरः संस्थितां वरसुधां षड्योगिनीवेष्टितां षड्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनी भगवतीं श्रीमातरं भावये। श्रीनाथाद्रतपालितत्रिभुवना श्रीचक्रसञ्चारिणी ज्ञानासक्तमनोजयौवनलस गन्धर्वकन्यादृतां दीनानामातिवेलभाग्यजननीं दिव्यां परालङ्कृतां श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिका लाक्षालसद्रागिणी सेवायात समस्तदेववनिता सीमन्तभूषाद्मितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरश्यामला मुन्याराधनमेदिनीं सुमवतां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनी
भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीराङ्गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गागौतमगर्गसन्नुतपदां गां गौतमीं गोमती श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। इति श्री भ्रमराम्बाष्टकं संपूर्णम्। चाञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत् संरक्षणीं तत्पदां चञ्चच्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत् प्रोद्भासिफालस्थली कर्पूरद्रवमिश्रचूर्णखदिरां आमोदोलसद्वीटिकां लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमराणमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पदाम्भोरुहां राजीवायतमन्दमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरः संस्थितां वरसुधां षड्योगिनीवेष्टितां षट्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथाद्रतपालित
त्रिभुवना श्रीचक्र संचारिणी ज्ञानासक्त मनोजयौवनलस गंधर्व कन्या धृता दीनानामाति वेल भाग्य जननी दिव्यां परालंकृता श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिका लाक्षालसद्रागिणी सेवायात समस्तदेववनिता सीमन्तभूषाद्मिता भावोल्लासवशीकृतप्रियतमा भण्डासुरच्छेदिनी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। धन्यां सोमविभावनीयचरिता धाराधर श्यामला मुन्याराधनमेदिनीं सुमवता मुक्तिप्रदानव्रता कन्या पूजन सुप्रसन्न हृदय काञ्चीलसन्मध्यमा श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचा कर्पूरवर्णस्थिता कृष्टोत्कृष्टसुकृष्टकर्मदहना कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजाङ्गगणगा गान्धर्वगानप्रिया गम्भीराङ्गजगामिनी गिरिसुता गन्धाक्षतालङ्कृता गङ्गा गौतम गर्गसन्नुतपदा गां गौतमीं गोमती श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। इति श्री भ्रमराम्बाष्टकं सम्पूर्णम्।